जानकीकान्तस्मरणं जय जय राम राम। एकपञ्चाशत्सर्गः तं समीक्ष्य महासत्त्वं सत्त्ववान् हरिसत्तमः वाक्यमर्थवदव्यग्रः तमुवाच दशाननं श्रीहरये नमः। तं समीक्ष्य महासत्त्वं सत्त्ववान् हरिसत्तमः वाक्यमर्थवदव्यग्रः तमुवाच दशाननम् अहं सुग्रीवसन्देशात् इह प्राप्तस्तवालयं राक्षसेन्द्रहरीशस्त्वां भ्राता कुशलमब्रवीत्। भ्रातुः शृणु समादेशं सुग्रीवस्य महात्मनः धर्मार्थोपगितं वाक्यम् इह चामुत्र चक्षमं। राजा दशरथो नाम रथकुञ्जरवाजिमान् पितेव बन्धुर्लोकस्य सुरेश्वरसमद्युतिः। ज्येष्ठः तस्य महाबाहुः पुत्रः प्रियकरप्रभुः पितुर्निदेशान् निष्क्रान्तः प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा सीतया चापि भार्यया। रामो नाम महातेजः धर्म्यं पन्थानमाश्रितः तस्य भार्या वने नष्टा सीतापतिमनोरथा। वैदेहस्य सुता राज्ञः जनकस्य महात्मनः समार्गमाणस्तां देवीं राजपुत्रः सहानुजः ऋष्यमूकमनुप्राप्तः सुग्रीवेण समागतः। तस्य तेन प्रतिज्ञातं सीतायाः परिमार्गणं सुग्रीवस्याभिरामेण हरिराज्यं निवेदितं। ततस्तेन मृते हत्वा राजपुत्रेण वालिनं सुग्रीवस्थापितो राज्ञे हर्यक्षाणां गणेश्वरः त्वया विज्ञातपूर्वश्च वाली वानरपुङ्गवः। रामेण निगतः सङ्ख्ये शरेणैकेन वानरः ससीता मार्गणे व्यग्रः सुग्रीवस्यत्यसङ्गरः। हरीन् सम्प्रेषयामास दिशः सर्वा हरीश्वरः तां हरीणां सहस्राणि शतानि नियुतानि च दिक्षु सर्वासु मार्गन्ते ह्यथश्चोपरि चाम्बरे। वैनतेयसमाः केचित्तत्राणिलोपमाः असङ्गगतयः शीघ्राः हरिवीरा महाबलाः। अहन्तो हनुमान्नाम मारुतस्य उरसस्तुतः सीतायास्तु कृते दूर्णं शतयोजनमायतं समुद्रं लङ्घयित्वैव तां दिदृक्षरिहागतः। भ्रमता च मया दृष्टा गृहे ते जनकात्मजा तद्भवान् दृष्टधर्मार्थः तपःकृतपरिग्रहः। परदारान् महाप्राज्ञा नोपरोद्धुं त्वमर्हसि न हि धर्मविरुद्धेषु बह्वपायेषु कर्मसु मूलघातिषु सज्जन्ते बुद्धिमन्तो भवद्विधाः। कच्च लक्ष्मणमुक्तानां रामगोपानुवर्तिनां शराणामग्रतस्थातुं शक्तो देवासुरेष्वपि न चापितृषु लोकेषु राजन् विद्येत कश्चन। राघवस्य व्यलीकं यः कृत्वा सुखमवाप्नुयात् तत्त्रिकालहितं वाक्यं धर्ममर्थानुबन्धिजा। मन्यस्व नरदेवाय जानकी प्रतिदीयतां दृष्ट्वा हीयं मया देवी लब्धं यदिह दुर्लभम् उत्तरं कर्म यच्छेषं निमित्तं तत्र राघवः लक्षितेयं मया सीता तथा शोकपरायणा। गृह्ययां नाभिजानासि पञ्चास्यामिव पन्नगीं नेयं जरयितुं शक्त्या सासुरैरमरैरपि विषसंसृष्टमत्यर्थं भुक्तमन्नमिव वुजसा तपस्सन्तापलब्धस्ते योऽयं धर्मपरिग्रहः। न स नाशयितुं न्याय्य आत्मप्राणपरिग्रहः अवध्यतां तपोभिर्यां भवान्
समाने समनुपश्यति आत्मनः सासुरैर्देवैः हेतुस्तत्राप्ययं महान् सुग्रीवो न हि देवोऽयं नासुरो न च राक्षसः न दानवो न गन्धर्वः न यक्षो न च पन्नगः तस्मात् प्राणपरित्राणं कथं राजन् करिष्यसि न तु धर्मोपसंहारम् अधर्मफलसंमितं तदेव फलमन्वेति धर्मश्चाधर्मनाशनः प्राप्तं धर्मफलं तावत् भवता नात्र संशयः फलमस्याप्यधर्मस्य क्षिप्रमेव प्रभत्स्यसे जनस्थानवदं बुद्ध्वा वालिवतं तथा रामसुग्रीवसख्यं च बुद्ध्यस्वहितमात्मनः कामं खल्वहमप्येकः सवाजिरथकुञ्जरां लङ्कां नाशयितुं शक्तः तस्यैष दुर्निश्चयः रामेण हि प्रतिज्ञातं हर्यक्षगणसन्निधौ उत्सादनममित्राणां सीतायैस्तु प्रदर्शिता अपकुर्वन् हि रामस्य साक्षादपि पुरन्दरः न सुखं प्राप्नुयादन्यः कुं पुनः तुद्विधो जनः यां सीतेत्यभिजानासि येयं तिष्ठति ते वशे कालरात्रीदितां विद्धि सर्वलङ्काविनाशिनीं तदलं कालपाशेन सीताविग्रहरूपिणा स्वयं स्कन्धावसक्तेन क्षममात्मनि चिन्त्यतां सीतायास्तेजसा दग्धां रामगोमप्रपीडितां दह्यमानामिमां पश्य पुरीं साट्टप्रदोलिकां स्वामिमित्राणि मन्त्रींश्च ज्ञातीन् भ्रातॄन् सुतान् हितान् भोगान् दारांश्च लङ्काञ्च मा विनाशमुपानय सत्यं राक्षसराजेन्द्र शृणुष्व वचनं मम रामदासस्य दूतस्य वानरस्य विशेषतः सर्वान् लोकान् सुसंहृत्य सभूतानि सचराचरान् पुनरेव तदा स्रष्टुं शक्तो रामो महायशाः देवासुरनरेन्द्रेषु यक्षरक्षो गणेषु च विद्याधरेषु सर्वेषु गन्धर्वेषु रगेषु च सिद्धेषु किन्नरेन्द्रेषु पतत्रिषु च सर्वतः सर्वभूतेषु सर्वत्र सर्वकालेषु नास्ति सः यो रामं प्रतियुध्येत विष्णुतुल्यपराक्रमं सर्वलोकेश्वरस्यैवं कृत्वा विप्रियमीदृशं रामस्य राजसिंहस्य दुर्लभं तव जीवितं देवाश्च दैत्याश्च निशाचरेन्द्र गन्धर्वविद्याधरनागयक्षाः रामस्य लोकत्रयनायकस्य स्थातुं न शक्ताः समरेषु सर्वे ब्रह्मा स्वयंभूश्चतुराननो वा रुद्रस्त्रिनेत्रः त्रिपुरान्तको वा इन्द्रो महेन्द्रः सुरनायको वा त्रातुं न शक्ता युधिरामवध्यं ससौष्ठवोपेतमदीनवादिनः कपेर्निशम्य प्रतिमो प्रियं वचः दशाननः कोपविवृत्तलोचनः समादिशत्तस्य वधं महाकपेः श्रीहरये नमः ससौष्ठवोपेतमदीनवादिनः कपेर्निशम्य प्रतिमो प्रियं वचः दशाननः कोपविवृत्तलोचनः समादिशत्तस्य वधं महाकपेः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे हनुमदुपदेशो नाम एकपञ्चाशः सर्गः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम जय आञ्जनेयस्वामिनः जय